वंदे संस्कृत मातरम् सर्वेभ्यः सुप्रभातम् स्वस्ति श्री शुभकृतनाम संवत्सरस्य भाद्रपद शुक्ल नवम्याः सोमवासरस्य तदनु द्वाविंशत्युत्तर द्विसहस्रतम वर्षस्य सेप्टेम्बर् पंचम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। प्रवाचकः अम्बालं पार्थसारथिः, वार्ता संपादकः सामला मोहनः। अद्यतन वार्ताः। बंग्लादेशे लक्षशः रोहिंग्याः स्थित्वा मादकद्रव्याणां आयुधानां च विक्रयणं महिलानां अपहरणं च कुर्वन्तः सन्ति। एतेषां निवारणाय वयम् अतीव कष्टम् अनुभवन्तः स्मः। किन्तु भारतदेशः स्वदेशे एतदर्थं विशेष प्रयत्नं करोति इत्येवं बंग्लादेशस्य प्रधानी शेख हसीना ह्यः उक्तवती। भारतदेशः गत आगस्ट मासे डिजिटल धन विनिमय विषये 750 अधिक 600 कोटि यूपीआई पेमेंट्स द्वारा 10.72 लक्ष कोटि रूप्यकाणां धन विनिमयं कृत्वा प्रपंचे एव विशेषस्थानं प्राप्तवान् इति। भारतस्य इस्रो अंतरिक्ष परिशोधना संस्थायाः 60.8 अधिक कोटि रूप्यकाणां मूल्ययुक्तानां 5 PSLV अग्नियानानां निर्माणाय हिंदुस्तान एरोनॉटिक्स लिमिटेड संस्था L&T कंसार्टियम संस्था च ह्यः संसिद्धे अभवताम्। आगामी नवविंशत्युत्तर द्विसहस्रतम वर्षाभ्यंतरे भारतदेशः आर्थिकरंगे प्रपंचे एव तृतीयस्थानं साधयिष्यति इति च SBI संस्था ह्यः एकस्मिन् परिशोधनापत्रे सूचितवती। करोना समये गर्भिणीनां बालानां पोषकाहार लोप निवारण विषये केंद्र सर्वकारेण आनीतायाः पोषण अभियान परियोजनायाः अनुपालने आंध्रप्रदेशः देशे एव द्वितीयस्थानं प्राप्तवान् इति। केरला राज्यस्य त्रिशूर नगरे संचालितासु दक्षिणभारतस्य खेलो इंडिया जूडो स्पर्धासु तेलंगाणायाः गुरुकुल विद्यार्थिन्यः त्रीणि पदकानि साधितवत्यः। चतुश्चत्वारिंशत् केजी विभागे के अनुषा रजत पदकम्, 50 केजी विभागे वी गंगोत्री कांस्य पदकम्, 70 केजी विभागे डी नक्षत्र कांस्य पदकम् च साधितवत्यः इति। तेलंगाणायाः भाग्यनगरस्य नामपल्ली महाक्रीडांगणे लीड वर्ल्ड 50 धार्मिक संस्थया संपूर्ण भगवद्गीता पारायण कार्यक्रमः ह्यः वैभवेन संचालितः। कुर्रा दुर्गाराव महोदयस्य अध्यक्षत्वेन संचालिते अस्मिन् कार्यक्रमे मुख्य अतिथिरूपेण साक्षि विरूपानंद स्वामी महोदयः, टी विश्वेश्वरराव महोदयः तथैव प्रायः षोडश सहस्रभक्ताः प्रत्यक्षरूपेण परोक्षरूपेण च भागं गृहीतवन्तः आसन् इति वार्ताः। अद्यतनं सुभाषितम्। एतदर्थं कुलीनानां नृपाः कुर्वन्ति संग्रहम् आदिमध्यावसानेषु नत्यजन्ति च ते नृपम्। भावः। महाराजाः विशिष्टपदेषु मुख्यपदेषु च कुलीनजनान्येव सर्वदा आयोजयन्ति। यतः एतेषां संस्कारकारणात् शिक्षणकारणात् च अनुकूलपरिस्थितिषु प्रतिकूलपरिस्थितिषु साधारणपरिस्थितिषु कठिनतरपरिस्थितिषु च राजानां कदापि न त्यजन्ति इति।